नवग्रहकरावलम्बस्तोत्रम् ज्योतिषधेवभुवनत्रयमूलशक्ते गोनाथभासुरसुरादिभिरीढ्यमान नृणांश्च वीर्यवरदायकादिदेव आदित्यवेद्य मम देहि करावलम्बं नक्षत्रनाथसुमनोहरशीतलांशो श्रीर्भार्गवीप्रियसहोदरश्वेतमूर्ते क्षीराब्दिजातरजनीकरचारुशील श्रीमच्चशाङ्कमदेहि करावलम्बम् रुद्रात्मजातबुधपूजितरौद्रमूर्ते ब्रह्मण्यमङ्गलधरात्मजबुद्धिशालिन् रोगार्तिहार श्रीभूमिजातममम देहि करावलम्बं सोमात्मजातसुरसेवितसौम्यमूर्ते नारायणप्रियमनोहरदिव्यकीर्ते धीपाटवप्रद सुपण्डितचारुभाषिन् श्रीसौम्यदेव मम देहि करावलम्बं वेदान्तधीतिपरिषिक्तबुधादिवेद्य ब्रह्मादिवन्दितगुरोसुरसेविताङ्घ्रे योगीश ब्रह्मगुणभूषितविश्वयेन वागीश देव मम देहि करावलम्बम् उल्लासदायककविभृगुवंशजाता लक्ष्मीसहोदरकलात्मकभाग्यधायिन् कामादिरागकर दैत्यगुरो सुशीला श्रीशुक्

सर्पाधिनाथसुरभीकरदैत्यजन्म गोमेधिकाभरणभासितभक्तिदायिन् श्रीराहुदेवमम देहि करावलम्बम् आदित्यसोमपरिपीडकचित्रवर्ण हे सिंहिकातनयवीरभुजङ्गनाथ मन्दस्य मुख्यसखधीवरमुक्तिदायिन् श्रीकेतुदेव मम देहि करावलम्बम् मार्ताण्डचन्द्रकुजसौम्यबृहस्पतीनां शुक्रस्य भास्करसुतस्य च राहुमूर्ते केतोश्च यः पठति भूरिकरावलम्बस्तोत्रं स यातु सकलांश्छ मनोरथारान् इति श्री श्रीनरसिंहराव् शर्म कृतनवग्रहकरावलम्बस्तोत्रम्